लिब्रियोफिस काल्क परिचयः इत्यस्मिन् स्पोकेन ट्यूटोरियल् मध्ये स्वागतम्। अस्मिन् पाठे वयं पठामः लिब्रियोफिस काल्क इत्यस्य परिचयः, लिब्रियोफिस काल्क मध्ये विविध टूलबार्स, काल्क मध्ये नूतनः प्रलेखः कथम् उद्घाट्यः, विद्यमानः प्रलेखः कथम् उद्घाट्यः, काल्क मध्ये प्रलेखः कथं रक्षणीयः, पिधातव्यः च। लिब्रियोफिस काल्क लिब्रियोफिस सम्पुटस्य स्प्रेडशीट् अङ्गम् अस्ति। यथा राइटर व्यापकरूपेण अक्षरसम्बद्धं तथा स्प्रेडशीट् व्यापकरूपेण सांख्यसम्बद्धम्। संख्यायाः भाषानिमित्तम् असौ तन्त्रांशः इति वक्तुं शक्यम्। इदं माइक्रोसॉफ्ट ऑफिस सम्पुटस्थं माइक्रोसॉफ्ट एक्सेल समम्। इदं निश्शुल्कम् ओपेन सोर्स च तन्त्रांशः अस्ति, येन इदं निश्शुल्कम् अनुकर्तुं पुनः उपयोक्तुं वितरितुं च शक्यम्। लिब्रियोफिस सम्पुटस्य प्रारम्भार्थं स्वस्य ऑपरेटिंग सिस्टम् त्वेन माइक्रोसॉफ्ट विंडोज 2000 अथवा तस्य प्रगत संस्करणं यथा एमएस विंडोज एक्सपी अथवा एमएस विंडोज 7 अथवा GNU लिनक्स उपयोक्तुं शक्येत। अत्र वयं ऑपरेटिंग सिस्टम् त्वेन उबुन्तु लिनक्स 10.4 तथा च लिब्रियोफिस सम्पुट संस्करणं 334 उपयुञ्ज्महे। यदि लिब्रियोफिस सम्पुटं न संस्थापितं तर्हि सिनेप्टिक पैकेज मैनेजर उपयुज्य काल्क संस्थापयितुं शक्यम्। सिनेप्टिक पैकेज मैनेजर इत्यस्य अधिकज्ञानार्थं कृपया उबुन्तु लिनक्स ट्यूटोरियल्स् पश्यतु। एतत् जालस्थाः सूचनाः अनुसृत्य लिब्रियोफिस सम्पुटम् अवारोपयतु च। लिब्रियोफिस सम्पुटस्य प्रथमपाठे सविवरणं सूचनाः उपलभ्यन्ते। स्मरतु, काल्क संस्थापयितुं कम्प्लीट इति संस्थापनम् उपयोजयतु। यदि प्रागेव लिब्रियोफिस सम्पुटं संस्थापितं तर्हि पटले उपरितन वामस्थं एप्लिकेशन्स् इति पर्यायं नुदित्वा ततः च ऑफिस ततः च लिब्रियोफिस पर्यायं नुदित्वा भवान् लिब्रियोफिस काल्क प्राप्स्यति। विविध लिब्रियोफिस अङ्गैः नूतनः संवादपिटकः उद्घाट्यते। लिब्रियोफिस काल्क अभिगन्तुं नूतन संवादपिटके स्प्रेडशीट् अङ्गं नुदतु। इदं मुख्ये काल्क गवाक्षे एकं रिक्तं प्रलेखम् उद्घाटयेत्। अधुना वयं काल्क गवाक्षस्य मुख्याङ्गानां विषये पठामः। काल्कस्थः प्रलेखः वर्कबुक इति उच्यते। वर्कबुक स्प्रेडशीट् त्वेन उच्यमानानि बहूनि पत्राणि समाविशति। प्रत्येकं स्प्रेडशीट् पङ्क्तिस्तम्भाभ्यां रचितैः कक्षैः युतं भवति। प्रत्येकं पङ्क्तिः क्रमाङ्केण, प्रत्येकं स्तम्भः च वर्णक्रमेण निर्दिश्यते। प्रत्येकं कक्षः यः पङ्क्तिस्तम्भयोः सम्पातम् आश्रयते सः तत्सम्बद्धेन पङ्क्तिक्रमाङ्केण स्तम्भवर्णेन च निर्दिश्यते। कक्षाः अक्षरं, संख्यां, सूत्रं तथा च अन्यां बहुविधां सामग्रीं दर्शनार्थं, परिवर्तनार्थं च कक्षीकर्तुं शक्नुवन्ति। प्रत्येकं स्प्रेडशीट् मध्ये बहूनि पत्राणि भवन्ति। प्रत्येकं पत्रे दशलक्षात् अपि अधिकाः पङ्क्तयः, सहस्रादपि अधिकाः स्तम्भाः च भवन्ति, येन एकस्मिन् पत्रे 1 अब्जात् अथवा शतकोटितः अपि अधिकाः कक्षाः समाविशन्ति। काल्क गवाक्षे विविध टूलबार्स सन्ति, यथा टाइटल बार, मेनु बार, स्टैण्डर्ड् टूलबार, फॉर्मेटिंग बार, फॉर्मुला बार, स्टेटस् बार च। इमानि टूलबार्स विहाय अत्र उपरिष्टात् इन्पुट लाइन् नेम बॉक्स चेति नामकम् इतोऽपि क्षेत्रद्वयम् अस्ति। टूलबार प्राधान्येन उपयोग्यपर्यायान् समाविशति, यान् वयं पाठप्रगतिगुणं पठामः। अधुना भवान् शीत् 1, शीत् 2, शीत् 3 च नाम्ना शीत् tab त्रयं स्प्रेडशीट् इत्यस्य अधस्तनवामकोणे पश्यति। प्रत्येकं tab द्वारा दृश्यशीट् युतं प्रत्येकं शीत् प्राप्यते, यस्मिन् श्वेतं tab भवति। अन्यत् शीत् tab नोदनेन तत् प्रत्येकं शीत् प्रकटति, तस्य tab च श्वेतं भवति। स्प्रेडशीट् इत्यस्य मुख्यविभागः यस्मिन् सामग्री निवेश्यते सः ग्रिड प्रारूपे विविध कक्षान् समाविशति। प्रत्येकं कक्षः पङ्क्तिस्तम्भयोः सम्पातः अस्ति। स्तम्भानाम् उपरिष्टात् पङ्क्तीनां च वामान्ते वर्णान्, क्रमाङ्कान् च समाविशन्त्यः धूसरकक्षाणाम् आवल्यः सन्ति। इमाः पङ्क्तिस्तम्भयोः शीर्षकाणि सन्ति।
स्तम्भः A इत्यत्र आरभते दक्षिणं प्रति च गच्छति। पङ्क्तिः 1 इत्यत्र आरभते अधस्तात् च गच्छति। इमाः पङ्क्तिस्तम्भयोः शीर्षकाणि कक्षसन्दर्भान् निर्मान्ति ये नेम बॉक्स क्षेत्रे आविर्भवन्ति। काल्क स्थानां विविध अङ्गानां पठनानन्तरं वयम् अधुना लिब्रियोफिस काल्क मध्ये नूतनः प्रलेखः कथम् उद्घाट्यः इति पठामः। स्टैण्डर्ड् टूलबार मध्ये न्यू चित्रकं नुदित्वा अथवा मेनु बार मध्ये फाइल पर्यायं नुदित्वा तत च न्यू पर्यायं नुदित्वा तत अन्ते च स्प्रेडशीट् पर्यायं नुदित्वा भवान् नूतनं प्रलेखम् उद्घाटयितुं शक्नोति। भवान् पश्यति यत् पर्यायद्वयेन अपि नूतनः काल्क गवाक्षः उद्घाट्यते। अधुना वयं स्प्रेडशीट् मध्ये पर्सनल फाइनान्स ट्रैकर कथं निर्मातव्यम् इति पठामः। स्प्रेडशीट् मध्ये कतिपय कक्षेषु सामग्री कथं निवेशनीया इति पठामः। अथ स्प्रेडशीट् इत्यस्य प्रथमशीटस्थं A1 इत्यनेन सङ्केतितं कक्षं नुदतु। SN इति शीर्षकं टङ्कयामः यत् पदानां क्रमशः क्रमाङ्कान् सूचयति यान् वयं स्प्रेडशीट् मध्ये निर्दिशामः। अधुना B1 इत्यनेन सङ्केतितं कक्षं नुदामः। आइटम्स इति अन्यत् शीर्षकं टङ्कयामः च। सर्वाणि पदनामानि यानि वयं स्प्रेडशीट् मध्ये उपयुञ्ज्महे तानि अस्य शीर्षकस्य अधः आगमिष्यन्ति। तथैव C1 D1 E1 F1 G1 चेति कक्षान् एकैकशः नुदतु। तथा च यथाक्रमं कोस्ट स्पेन्ट् रिसीव्ड दते अकाउंट चेति शीर्षकाणि लिखतु। वयम् अनन्तरं एषु प्रत्येकं स्तम्भे सामग्रीं निवेशयामः। एकवारं लिखितं चेत् भविष्यत् उपयोगाय भवता इदं स्प्रेडशीट् रक्ष्यम्। इमां सञ्चिकां रक्षितुं मेनु बार मध्ये फाइल इत्यत्र ततः च सवे एस् पर्यायं नुदतु। पटले संवादपिटकः आविर्भवति यत्र नेम क्षेत्रे भवता भवदीय सञ्चिकायाः नाम लेखनीयम्। अथ सञ्चिकायाः नाम पर्सनल फाइनान्स ट्रैकर इति निवेशयतु। नेम क्षेत्रस्य अधः सवे इन् फोल्डर क्षेत्रम् अस्ति यत्र भवता धारिकानाम लेखनीयं या भवदीयां रक्षितसञ्चिकां समाविशेत्। अथ सवे इन् फोल्डर क्षेत्रे अधस्तनबाणं नुदतु। धारिका पर्यायाणाम् आवली आविर्भवति। अत्र वयं धारिकां चेतुं शक्नुमः यस्यां वयम् अस्मत् सञ्चिकां रक्षितुम् इच्छामः। वयं डेस्कटॉप पर्यायं नुदामः येन सञ्चिका उत्पीठे रक्षिता भवेत्। अधुना संवादपिटके फाइल टाइप पर्यायं नुदतु। इदं सञ्चिका प्रकार पर्यायाणाम् आवलीम् अथवा यस्य अन्तः भवान् सञ्चिकां रक्षितुम् इच्छति तद् सञ्चिका एक्सटेन्शन् दर्शयेत्। लिब्रियोफिस काल्क मध्ये उत्सर्ग सञ्चिका प्रकारः ODF स्प्रेडशीट् अस्ति यः .ods एक्सटेन्शन् कल्पयति। ODF इत्युक्ते ओपेन डॉक्युमेंट फॉर्मेट् यत् ओपेन स्टैण्डर्ड् अस्ति। लिब्रियोफिस काल्क मध्ये उद्घाट्यमानं .ods प्रारूपं विहाय भवान् भवदीय सञ्चिकां .xml .xlsx .xls प्रारूपे अपि रक्षितुं शक्नोति या MS Office Excel प्रोग्राम मध्ये उद्घाट्येत। बहुत्र प्रोग्राम मध्ये उद्घटत् अन्यत् प्रसिद्धं सञ्चिका एक्सटेन्शन् .csv अस्ति। टेक्स्ट् फाइल प्रारूपे स्प्रेडशीट् सामग्रीं संगृह्णातुम् इदम् उपयुज्यते यत् सञ्चिका आकारं बहुशः न्यूनीकरोति सुवाह्यं च अस्ति। वयं ODF स्प्रेडशीट् पर्यायं नुदिष्यामः। भवान् पश्यति यत् ODF स्प्रेडशीट् एण्ड विथिन् ब्रैकेट्स् .ods इति सञ्चिका प्रकारः फाइल टाइप पर्यायस्य पार्श्वे आविर्भूतः। सवे पिञ्जं नुदतु। इदं भवन्तं टाइटल बार स्थं यादृच्छिकम् एक्सटेन्शन् तथा च सञ्चिकानाम्ना सह काल्क गवाक्षं प्रति नयेत्। उपर्युक्त चर्चित प्रारूपाणि विहाय .html प्रारूपे अपि स्प्रेडशीट् रक्षणं शक्यं यत् वेब पेज प्रारूपम् अस्ति। यथा पूर्वं स्पष्टीकृतं तथैव इदं करणीयम्। मेनु बार मध्ये फाइल पर्यायं ततः च सवे एस् पर्यायं नुदतु। अधुना फाइल टाइप पर्यायं ततः च HTML डॉक्युमेंट धनुरावरणे च OpenOffice.org काल्क पर्यायं नुदतु। असौ पर्यायः प्रलेखाय .html एक्सटेन्शन् ददाति। सवे पिञ्जं नुदतु। अधुना संवादपिटके आस्क व्हेन नोट् सेविंग इन् ODF फॉर्मेट् पर्यायम् अङ्कयतु। अन्ते कीप करेंट फॉर्मेट् पर्यायं
नुदतु। भवान् पश्यति यत् दोत् एचटीएमएल एक्सटेन्शन् सह प्रलेख रक्षित अभवत्। यदा वयं स्प्रेडशीट् जालपर्णत्वेन दर्शयितुम् इच्छाम यत् वेब ब्राउजर प्रोग्रं द्वारा उद्घटति तदा इदं प्रारूपम् उपयुज्यते। यथा पूर्वं स्टैण्डर्ड् टूलबार मध्ये केवलं एक्स्पोर्ट् डायरेक्टली अस् पीडीएफ पर्यायं नुदित्वा प्रलेख पीडीएफ प्रारूपे निर्यातुं शक्य। स्थानं चिनोतु यत्र भवान् रक्षितुम् इच्छति अथवा मेनुबार मध्ये फाइल पर्यायं तत च एक्स्पोर्ट् अस् पीडीएफ पर्यायं नुदित्वा अपि भवान् इदं कर्तुं शक्नोति। आविर्भवति संवादपिटके एक्स्पोर्ट् पर्यायं नुदित्वा सवे पिञ्जं नुदतु। पीडीएफ सञ्चिका निर्मिता भवेत्। फाइल तत च क्लोज़ नुदित्वा एनं प्रलेखं पिदधाम। अग्रे लिब्रियोफिस काल्क मध्ये विद्यमानः प्रलेखः कथम् उद्घाट्यः इति पठामः।